विवेकवार्ता विरहेऽपि पद्मे गुरुत्वभाजोऽस्य कुचद्वयस्य गिर्युत्तमा बिभ्रति शिष्यभावम् क्षमादराणाम् क्षममेतदेषाम् रमेकराभ्याम् रचितार्दनस्य त्रैलोक्यभिक्षोरतनुप्रदानम् स्तनावुदारौ तनुतस्तवेमौ तृणीकृताष्टापदशैलशृङ्गौ कुचौ हिरण्याचलसम्पदम् ते प्रह्लादहेतु नियतम् भजेते तनोति मातस्ततयेव नूनम् नृकेसरी तत्र न कक्षतानि उत्तुङ्गयोस्तुल्यमुरोजयोस्ते गदन्ति खर्वम् खतमम्ब कुम्भम् तत्कार्यभूतः प्रथयत्यगस्त्यः तत्र स्वहेतौ परिमाणमेतत् रतव्रतारम्भकृते रतीशौ हरिद्रया लिप्तमधोक्षजाय माता रमे मङ्गलनालिकेर युगम् ददौ किम् त्वदुरोजयुग्मम् तवायमम्बस्तनयोः सखायौ ददाति कुम्भौ शिरसेति नूनम् ग्राहग्रहात्रातुमहो गजेन्द्रम् त्वराहरेः क्वापि पुरा विरासीत् उरोजयुग्मम् तव युक्तिभूम्ना करीन्द्रकुम्भौ कथयन्ति मातः आभाति तस्योपरिमौक्तिकश्री रोमालिशुण्डाचलसत्युपान्ते चन्द्रेण चक्रमिथुनम् कृत विप्रयोगत्रासादपेक्षित तदीयजनावलम्बम् वक्षोरुहद्वयमिषेण विदुष्वसस्ते प्राप्याङ्गपृच्छति निरन्तरसङ्गतिम् तत् सोढुम् कराभिहतिमप्रभवन् वधूनाम् द्राक्कन्दुकस्तनतयाम् बतवावतीर्णः तत्राप्यहो भजति शौरिकरोपमर्दम् क्षिप्तः सुदृग्भिरयते क्व न मर्दनानि नित्योल्लसद्घुसृणधातु निवेश हृद्यौ मातस्तवस्तनगिरी जयतः कठोरौ अध्यापितम् कठिनतामरविन्दनाभेः आलिङ्गनेषु किल येन भुजान्तराळम् घटिकाशतविश्रुतोच्छ्रयम् घनसाहित्यमदस्तनद्वयम् कुरुते कविचक्रनिर्जयम् कमलेकान्तगुरुप्रबोधयम् सुरुतरुचिरलीला शोभितो सावितिश्रीः पृथुलकुचयुगम् त्वम् प्रेयसे देवि दत्से स तु तदपि गृहीत्वा चापलादम्बरम् ते हरति परहिरण्यम् हर्तुरेष स्वभावः उन्नमत्सरमनुन्नमत्सरम् कन्दुके कलश सिन्धुकन्यके पीनतोषितमपीनतोषितम् भाति ते युगमुरोरुहोरहो उदग्रहारम् कुचमण्डलम् ते जनार्दनो देवि जगत्यधीशः निपीडयत्येष करग्रहेण कारुण्यवार्ता क्व हिरण्यहर्तुः मदम्भभोग्यायतमल्यजुष्टे तव स्तनद्वन्द्वगिरीशमौळौ निकाममुद्वृत्ततया निपत्य लुटत्यसौहारसुरस्रवन्ती पीतस्तनस्ते कमले शिशुत्वे पितामहः सोजनि नित्यतृप्तः सदा तदास्वादकरः समुक्ताहारोम्बकेनापतताभिधानम्
కళ్యాణి భావత్కకుచాగ్రజాగ్రత్ ప్రత్యగ్రహార స్ఫుటమౌక్తికాని ప్రాయః సుమేరుం పరితశ్చరంతి పటోన్యుఢీనీవ పరిస్ఫురంతి స్తనయోరనయోస్తవాంబురాశే స్తనయే దివ్యతి దివ్యహారయష్టిః పరితః పృథుళారవిందకోశం ప్రచలంతి కళహంసమాలికేవ మదనోపవనే మదుంబదేహే తవ బాహే కృతవల్లికా విమాహే నవపల్లవ పుల్ల పుష్పభూయం యదుపర్యంగుళయో నకాశ్చయాంతి అంబోజ బంధురయమంబురుహాన్ దవీయాన్ తత్సన్నిధిం జిగమిపుస్తనయే పయోధేః అంబోజమంబతవ హస్తతయావతీర్ణం సౌవర్ణకంకణమిషా నికషాసమింధే ఆమ్రేడితత్వత్కరపద్మరాగః అత్యుజ్వలైః కంకణపద్మరాగైః లీలాశుకో దాడిమబీజలుబ్ధో విశ్వంబర ప్రేయసి విప్రలబ్ధః కృతాంచనౌ కంచన కంకణస్థ సంక్రందనగ్రావమహస్తరంగైః కళ్యాణి పాణి కనతస్తరాం తే శైవాలమాలాభిరివారవిందే ఇంధేతావకపాణిశోణిమభరః కళ్యాణి నైసర్గికః పద్మే కంకణ పద్మరాగకిరణ శ్రోణీభిరాప్యాయితః తత్సంరూఢ బిడాలలోచన సుహృద్ వేదూర్యవీక్షాభయాద్ గచ్చద్విభ్రమకీరవారణఘనా యాసేన చామ్రేడితః కాంచీ కవీంద్రగవనాదపి కోమళం తే కళ్యాణి పాణితలమంబుజనాభకాంతే అశ్రాంతమర్తిషు బహుష్వభితన్యమానా దానశ్రమాదరుణిమా నముపైతి నూనం న కేవలం నాగనగేశకాంతే హస్తో నను స్వర్ణగతోధికస్తే యం సంప్రదానీ కురుతే సనిస్వం సోపిక్షితౌ స్వర్ణగతోధికః స్యాత్ అసావనష్టాపదమర్థినం ద్రాక్ అష్టాపదావాసమహో విధాయ ఆపత్కథాదూరగమబ్ధిగన్యే కరోతి కళ్యాణి కరస్త్వదీయః దీనాదానైస్త్వత్కరాబ్జాదుపాత్తైః దేవి స్థానే స్వర్ణవత్వం ప్రపన్నాః ఆసన్నేతే సింధుకన్యే నదీనాః చిత్రం నిత్యం భాంతి లక్ష్మీకుమారాః కణత్కనక కంకణోల్బణమణి ఘృణిశ్రేణికా మహాసరిదుదంచితం మకరమత్స్య రేఖావృతం ప్రసహ్య మధునాశనం కృతవతైవ కృష్ణేన తే కరాంబురుహమిందిరే కలితపీఠనం రాజతే స్వర్ణస్ఫురద్బహువిధోర్మికమబ్ధికన్యే రత్నాకరం తవ కరం నిగతంతి సంతః ఆక్రాంత సర్వభువనో హి జనార్దనోऽసౌ దుర్ధర్షతాం వ్రజతి యస్య పరిగ్రహేణ పాలకం సుమనసం తవ స్థిర ఛాయమబ్ధి తనయే సమాశ్రయే పంచశాకమిహ భవ్యకల్పకం దానవారి పదపోషణక్షమం జనని మరకతాది సార్ధమారక్తరత్నైః విధుముఖి నిహితస్తే వ్యర్థమేవోర్మికాసు
प्रसुमरकरदीदित्यङ्कुरैरङ्गुलीनाम् परिभजति यतोऽसौ पद्मरागाभिशेषम् रागम् रमे तव शुभाङ्गुलिसङ्गलब्धम् वीटीमुरान्तकमुखे प्रकटीकरोति मुक्ता सवर्णनवचूर्णगनागवल्ली पर्णात्मनो न खलु रागकथान्यता स्याः भवन्दकूपे पतिताय मह्यम् दुर्मोचकर्मोत्करकर्कशाय करावलम्बम् कमले ददासि तदञ्चलम् ते तत एव रक्तम् दधति नकास्तवाम्बतनु हेमलता बभुजा रुचिरकरारविन्दचलदङ्गुलिकोटिजुषः सरय सरस्वती झरसमापतनोपनता ह्रदतनु वीचिकञ्चल समुज्ज्वल फेनतुलाम् समान नामा सविधुः समानसे दशेह भावानिति मातरीर्ष्यया प्रशस्तयोस्तावकहस्तयोर्विदुः दशावतारान् विधदेन कात्मना विभाति वाराशिवरेण्यकन्या प्रशस्तास्तोल्लसितो नखात्मा विधुर्विचित्रागमयेव नूनम् नासौ तुलामेति यतः तदापि क्षत्रम् तदेव कथयन्ति बुधाक्षतेभ्यो यत्रायते यदुपतेर्दयिते ततोऽहम् यत्प्रत्युत क्षतशतम् तनुते प्रियाङ्गे नक्षत्रमेव तदवैमि नखम् त्वदीयम् पातो जक्षभुजन्तराळवसते पद्मालयायाश्चिरम् पाण्योर्दक्षिणवामयोस्थितिमती पद्मे दिशेताम् श्रियम् यत्रैकम् हरिदृश्ययोर्मुकुलितम् खेदाददाक्षिण्यवत् योगोत्थाद्ध्रुवमन्यदेति हसितम् दाक्षिण्यशाल्याश्रयात् रोमालिन्द्रागुद्गतम् नाभिरन्द्रात् व्याळीम् विद्मः पद्मगेः भवत्याः गाढो रोजस्मेरहारग्रजाग्रत् रत्नम् नूत्नम् तच्छिरस्यम् प्रतीमः शौरे सूरात्मनोक्ष्णः समजनियमुनेत्युद्गतेर्ष्येव गङ्गा जाताङ्घ्रौ तस्य गौणी किल तदपि तवा पत्यतेऽन्यत्र निन्दाम् तस्याः कर्तुम् तवासौ किमभवदुदरे भानुजा रोमराजीव्याजाद्विश्वाम्बपत्न्या विदुरुदुरभवम् मुख्यवृत्त्या ह्यपत्यम् जेतुम् कंसारिमाराद्यवसितमधिका माजिसङ्घस्तनक्ष्मा वृद्भ्यामभ्यासदेशे तव जयति तयो रोमरेकाशतघ्नी दत्ते नाभिरमे सज्जगनधरणि मृन् मण्डले यन्मुखोऽद्यत् तप्तायः पिण्डपातस्थल नियमकृते क्लुप्तगर्त प्रतीतिम् अभ्युद्गतादररसग्रहणाय रोमा रेका षढिङ्ग्रततिरम्बपति प्ररूढम् उत्तुङ्गसङ्गतमुरोजगिरीन्द्रयुग्मम् उल्लङ्घितुम् चिरमुपायमुदीक्षते किम् रत्नावलीतव रमे वरमेखलायाम् अङ्गारपङ्क्तिरविदूरगता तु तस्याः रोमावली तदुपजात विशीर्णमूला धूमाकृतिम् वहति शक्रमणीव नीला
निःश्रेणिकानाथदृशोरुरोज दुर्गादिरोहे तव रोमरेखा लावण्यलक्ष्मी वरवेणिका वा रतीश भूपाल कृपाणिका वा सत्वद्गर्भसमुद्भवोऽपि अयुतः शुक्सन्दायकैः पञ्चेषु पितरं च वञ्चयति तत्पञ्चायुधं माधवम् लग्नानूनमतो जगज्जननि ते रोमावलिच्छद्मना तातद्रोहि सुतप्रसूत्युपनता दुष्कीर्तिरेवोदरे रज्जुं रोमाळिरूपां गुरुकुचकलशालम्बिनीं जीवनार्थी प्रातस्त्वन्नाभिवापी परिसरमनयन् मन्मथो जाततृष्णः दृष्ट्वा तामत्यगाधा मिहन पुनरलं दैर्घ्यमस्या इति श्रीः तामौज्झत्तत्र रज्जुं न तृष उपरति शम्भरध्वंसिनः स्यात् तामौज्झत्तत्र रज्जुं न तृष उपरति शम्भरध्वंसिनः स्यात् रज्जुं रोमाळिरूपां गुरुकुचकलशालम्बिनीं जीवनार्थी प्रातस्त्वन्नाभिवापी परिसरमनयन् मन्मथो जाततृष्णः दृष्ट्वा तामत्यगाधा मिहन पुनरलं दैर्घ्यमस्या इति श्रीः तामौज्झत्तत्र रज्जुं न तृष उपरतिः शम्भरध्वंसिनः स्यात् ऋग्विक्रमे रतिमके ननु यौवनात्मा नाभिबिलावटयुतोदरवेदिकायां यूपं मिनोति तव रोमलता स्वरूपम् शङ्केश्य सङ्गतमुरोजयुगं च शालम् रतीशमातस्तव रोमवल्लिका मयि मनोज्ञा यमुना पुनातु माम् वलित्रयं यत्र तरङ्गविभ्रमम् बिभर्तिहारां शुचयश्च फेनताम् स्तनाद्रिभाजिस्थिरहारशोभा सुधाम्बुदौ रोमलता मुरारेः वटच्छदस्यादुदरं तवाम्ब वलित्रयं चित्रमिहोपधानम् नाभिसरोरोधसि नालिकेर द्रुमभ्रमं रोमलता ददाति तदग्रलग्नौ तनुतस्तव श्रीः स्तनौ पुनस्तत्फलयुग्मशङ्खाम् नाभीसरश्चिरमगाधतरं विधाय नारायण प्रणयिनि श्रमिणा विधात्रा रोमावळी तव विभाति तटे तदीये क्षिप्तेव तत्खनन हेतुरयः शलाका सरितो गिरितोऽवतीर्य निम्नम् प्रविशन्त्यम्ब तवत्र नाभिगर्तात् तनुरोमलता कलिन्दजाहो स्तनशैलान्तिकमारुरुक्षतीव दायादः पितुरेष नाभिकमले दामोदरस्यैधते धातेत्येवमसूययेव जननि प्रेप्सुस्ततोऽप्युच्छ्रयम् नाभीकूपसमुत्थरो मलतिका नाळाग्रजाताद्भुतत् स्पारो रोजसरोजकोशयुगमध्यास्ते सुतास्ते स्मरः जगत्त्रयी चेतन जन्म हेतौ वलित्रयी भाति तवोदरेऽस्मिन् नारायण प्रेयसि नाभिकूप
निपानसोपान परम्परेव जित्वा जगन्ति विशिकैर्जगदम्ब जयित्रा स्तम्भम् तवाङ्गभुवि रोमलताच्छलेन मिन्वन्मनोज नृपतिर्जितलोकसङ्ख्याम् मूले किमस्य तिसृभिर्व्यलिखद्वलीभिः स्नातस्य नाभिसरसि ध्रुवमब्धिकन्ये संजग्मुषो रतिपतिव्रतिदः समाधिम् आषाढमेव कलये तव रोमराजिम् अस्यावलित्रितयमस्य च दर्भकूर्चम् नाभीवापि सविध भुवि ते यौवना रामवृद्ध्यै न्यस्तम् रोमावलिमय घटी यन्त्रदारुस्मरेण मूले तस्य स्फुरति रचितम् पादविन्यासहेतोः सोपानानाम् त्रितयमुदधे पुत्रिवल्यात्मना किम् दीर्घम् नाभिविवरसरसो देवि गम्भीरिमाणम् स्पष्टम् द्रष्टुम् वृषगिरिपते रक्षमा वक्षिमीनौ गाम्भीर्यैकस्मदमपि रसैः पूरितम् मानसम् यत् तस्य स्वैरम् पतति जलधे पुत्रि तत्रैव नित्यम् आश्रित्य सज्जघनहस्तिगिरिस्थितायाम् पञ्चायुधो वृषमुदञ्चति देवि काञ्च्याम् नाभीमनन्तसरसीम् कलये खगेन्द्र स्तम्भम् च रोमलतिकाम् वलिधिष्ण्यभाजम् जगनपुलिनवत्याम् केशशैवालभाजी त्रियुगनयनमीनैस्तृष्णया सेवितायाम् त्वयिरसभरितायाम् दिव्यसौन्दर्यसिन्धौ नलिनमुखि विधत्ते नाभिरावर्तशोभाम् त्वन्मध्ययष्टिम् परिवेष्ट्य शेते नाभिबिलान्ते रशनापृथाकुः असावपूर्वः कमले यदीयानि अङ्गानि सर्वाणि च रत्नवन्ति मध्यात्मना जननि शब्दगुणेन योगात् जग्राह शब्दमतुलम् रशनागुणस्ते शौरे श्रवो वियति सौति सुखम् सशब्दैः तुष्ट्यै विशिष्य किल शिष्य गिरो गुरो स्युः रतितन्त्र रहस्यमम्ब शब्दैरमणीयैर्विशदम् प्रकाशयन्ति रसनैव रतिप्रियस्य नूनम् रशनासाविति लेखक प्रमादः उपाश्रित मध्यममब्धिकन्यके मणिप्रभाभिः शमितोत्तमस्थितिः असौ कृतश्री मदनादरारमे न मेखला न प्रतिभाति मेखला यदनन्तपाणिनिहितम् सुमध्यमे वलते सुवर्णमयसूत्रमम्बते गुणवृद्धिमन् प्रकृतिशोभनो मुना नियतम् शुशब्द निचयोभिधीयते
श्रुतिमञ्जुनादनिचयैरभिरामा सवलग्ननाभिजगनद्युतिहेतुः विलसन्त्यनन्तसरसक्षियुगाय स्वदते मुकुन्ददयिते तव काञ्ची काञ्चीं मुक्तिक्षेत्रमाहुर्जगत्याम् इन्दे चित्रा तावकी देवी काञ्ची अप्यार्याणां योगिनां मोक्षहेतोः चेतो यस्यां बध्यते ताक्ष्यकेतोः लब्धवासमधिकाञ्ची देवी सत् रत्नजातमभिजातदीप्तिकृत् कंसहिंसनकटाक्षपात्रताम् विन्दतीति कैवत्र विस्मयः अल्पादल्पं त्वद्वलग्नं च लग्नं वासस्तस्मिन्नर्थतः शब्दतश्च अम्बस्नेहादम्बरं वीक्ष्य काञ्ची दम्भाद्विद्युत्तत्र विद्योतते किम् अक्ष्यपदादनुतस्तव मध्यात् अम्बरमेवरमम्बरमेव अस्य हि वैभवमस्तविवादम् विप्रतिपन्नमनैन्द्रियकत्वम् अन्वप्यदस्तव वलग्नमिहाम्बकाञ्ची अप्यम्बरं स्तनभरं च बिभर्तियुक्तम् आहुर्यतोऽद्व्यनुककारणमप्यणुं तम् आधारमत्र कतिचिज्जगतोऽखिलस्य कार्श्यं दृष्ट्वा कमलनयने नेत्रमेकं भवत्या दत्तं मध्यं प्रति तव पतिस्तत्र तु स्पर्धयेव नेत्रद्वन्द्वं रुचिरमदिशत् तद्विचित्रं त्रिनेत्रो जातोऽप्येष प्रथयति कथं सम्पदं शम्बरारेः पयोजनाभप्रियपत्नि विष्णु पदारविन्दव्यपदेशमेव निरीक्ष्य मध्ये नियमेन तत्र नेत्रं मुदा त्वं निदधासि नूनम् नेत्रेण नीरनिधिपुत्रि नितान्तयोगात् मद्यं न चाक्षुषमिति क्षममेव मातः आसन्नतापि सुतरामतिदूरतेव प्रत्यक्षतां प्रतिरुणाद्धि यथाञ्जनादौ अत्यल्पभावात् तव देवि मध्यो हरेः कटाक्षा विषयो यतोऽभूत् अतुल्य कल्याण गुणाश्रयस्यापि अजस्रबन्धोऽस्य किलानुरूपम् सुरासनश्री प्रथने निदानम् उपेन्द्र सन्तोषकृदब्धिकन्ये वलग्नमेतत् रुचिरोरुरम्भा विलग्ननेत्रं कलये बलघ्नम् परमादिषु मातरादिमम् यदिदं कोशकृताः मध्यमम् अमरः किल पामरस्ततः स बभूव स्वयमेव मध्यमः अधिकाञ्चितताभिवृद्धिमत्यापि अभिजातश्रुतिमञ्जुशब्दपङ्क्त्या अतिभङ्गुरयेव शून्यवादम् न जहौ माध्यमिकक्रमस्त्वदीयः जननि स्मृतिजन्ममूलभूतम् तनुमध्यं तव सन्ततानुमेयम् तदिहोपनतं पुरस्तनाङ्गीकृतसद्गौरवदर्शनानुरोधात्
न परं तव रम्यसीधुमित्रम् वचनं पञ्चमभूतमब्धिकन्ये अपि तु स्फुटमेकलाकलाप प्रसरच्चब्दगुणोज्ज्वलं वलग्नम् प्रबुद्धदीप्तौ प्रबलागमं ते हसत्यशेषाम्बगुरौ नितम्बे अन्ते वसन्तस्य तु मध्यमोऽयम् स्थाने समातिष्ठत शून्यवादम् मकरध्वजराजभद्रपीठम् पुलिनं भूषणकान्तिरत्नसिन्धोः जलजायतने पृथुत्वदीयम् जगनं यौवनहस्तिमस्तकं वा कामाङ्कुशेन कलितक्षतमच्युतेन पादोऽधिपुत्रिपृथुलं जगनं भवत्याः हस्तीन्द्रमस्तकमपूर्वमिदं यदस्याः हस्तावुभौ लसतवूरुमिषादधस्तात् करस्तीकर्तुं यां भगवति तवोरुष्ट्रियमसौ करी नित्यं काङ्क्षत्यभिलषति तामेव कदली अतस्तामीर्ष्यातः प्रसभमभिमध्नानि कलभो द्वयोरेकत्रेच्छा जनयति मिथो द्वेषमधिकम् प्रकाशयत्पद्मगृहे मदावः हरेरनेकाकृतिनेत्रसम्पदः शुभोरुरम्बाद्वयशोभितं दिवम् जयत्युदारं जगनस्थलं तव प्रकृतिः समदर्शितां मृदूनां नितरामुन्नतिभाजिनी च केच प्रथते समता यतस्त्वदूर्वोः करभेदे विवरे च कुञ्जराणाम् करभः कलभः प्रशस्तहस्तः कदली चाप्युरवस्युरम्बकान्त्या ननु तत्र च मुख्यवर्णदैर्घ्यात् कथयन्त्यूरुपदं त्वदीयसक्नोः तवोरुलक्ष्मीं द्विरदः करस्तां कर्तुं कृताशा मधुपायमत्ताः दिशन्ति दानं तदभीष्टसिद्धिं नापन्नपात्रार्पणतो हिनार्थः असावसारोऽन्तरतीव कर्कशो मलीमसश्चोपरि कौञ्जरः करः इति त्वदूरू हसतो हरिप्रिये कर्ण्यपास्ते करभस्तु दूरतः विबुधास्तव वर्णयन्ति जङ्घे शरधीदाशरथि प्रिये स्मरस्य न वयं बहुमन्महे तदेतत् न हि पृष्टीकुरुते मनोभवस्ते प्रमिळन्तु शतानि काहळानां शरधीनां समुदेतु वा सहस्रम् कमले तव जङ्घयोस्ततः किं शतमन्धाः किमवेक्षितुं क्षमन्ते काहलः कमलमन्दिरे भवत् जङ्घयोश्रियमचूचुरद्यतः तन्यते बहुमुखप्रभञ्जनः क्षोभितेन निनदस्ततो मुना तनोति सिन्धोस्तनये मनोज तूणीरशङ्खां तव देवि जङ्घा तद्बाणभूतं कमलं तदग्रे पादपदेशेन यदा विरस्ति वृन्देन वृन्दाकरसुन्दरीणां
नन्देष्टसूनोः सखिवन्दनीये मन्देतरानन्दथुमूलकन्दे वन्दे भवत्याश्चरणारविन्दे यौ यस्य पादौ यदुवर्यभार्ये तस्यैव दृष्टौ गतिदायिनौ तौ चित्रं तदेतच्छरणौ तवेमौ गजेन्द्रयोग्यां दिशतो गतिं नः नलिनायतने नवं प्रवाळं पदयोस्तावकयोर्लवं प्रतीमः अत एष बिभर्ति पल्लवाख्यां भजते पादपशब्दमस्य पाता पदयोर्द्वितयं ननु त्वदीयं भजते स्वामिनि बालमित्ररागम् अत पल्लवरूपमश्नुते तत् प्रतिषेधन्ति हि बालसख्यमार्याः यद्वस्तु यद्गुणवता कलितानुषङ्गम् तत्तद्गुणीति विदितं तव पादपद्मे अत्यन्तरागिणि कृतं हृदयं मुनीनां वैराग्यमेव भजतीति विचित्रमेतत् पादान् सहस्रमपि बालसरोजबन्धोः पादद्वयी जयति ते जगदम्बदीप्त्या बंहीयसामपि न सद्वसुहारकाणां प्रायो जयः कुवलयार्तिकृतां कुतः स्यात् नवप्रवाळादपि कोमलं ते न वन्दते कश्चरणारविन्दम् शनैरनैषीद् दृषदं यदम्ब स्पृशन् सशङ्कं भगवान् विवाहे शुभतरलक्षमब्जशुषमायतनं जगतां जननि शुचिद्विजैः श्रितमिदं पदमस्यमपि परमियतीभिदा प्रथममभ्युदयं दधता त्वहिमरुचा समं हिमरुचा चरमं चरमे प्रद्वेष्टि यः पादरुचिं तवाग्र्यां तमिन्दिरे द्रष्टुमयोग्यमाहुः दृष्टान्तमत्र प्रतिषिद्धि उद्यन्तमादित्यमुदाहरामः न वर्णतः केवलमीप्सितार्थ दानादपि त्वच्छरणौ सुरागौ श्रियैव नोदञ्चित पद्मजाता विमौ जगत्पूज्यतयापि मातः अचेन्द्रभर्गादिसुरव्रजेढिते भजे तव क्षीरदिजे पदाम्बुजे व्यनक्ति सक्तं यदलक्तकं हरेः उरस्तटे तस्य परत्वमुच्छैः उदारसन्देहमुषं वितन्वती मुदारसन्देहभृतां चिदात्मकम् सदारविन्दे व्युदयन्तमिन्दिरे पदारविन्दे हसतश्रिया तव अपि नीरजस्फुरणहार्यहो रजस्फुरणापहारि पदयोर्द्वयं तव अपि हंसक प्रणयिधूत हंसकं गमनेन पद्मभवने विशोभते कौचिदङ्घ्रिकमले तव श्रितौ कंसहिंसन पुरन्ध्रिहंसकौ मञ्जुलैरखिल रञ्जकौ ऋतैः मानसे विहरते मधुद्विषः राजच्छोभनकाश्रितं शुभकरं राजीवराजी सुहृत् पद्मे गाढतमोहरं तव पदं बालार्कबिम्बं च तत्
यद्यप्यम्ब समं तथापि विदितो भेदस्त्वियानेन योः अर्घ्यं संस्कृतमुत्तरस्य कलयन्त्याद्यस्य पाद्यं बुधाः तव भगवति वन्दे दिव्यपादारविन्दे सदसि यदभिषेकं शम्भुजं भारिमुख्याः स्वमुकुटघटित स्वशाकि निष्पन्न पुष्प प्रसृमरमकरन्दैरन्वहं तन्वते ते प्रणतिषु तव पुण्यद्वन्द्वमासीत् पुरारेः प्रणिपतनत एकं लोकमातस्त्वधङ्ग्र्योः चिरविरह कृशस्य स्वावतंसामृतांशोः तव नखमयतारायोजनेन द्वितीयम् चरणनलिनयुग्मं संसृति क्लेशसिन्धोः तव हरिसखि सन्तस्तारकं सङ्गिरन्ते इदमुचितमवैमो येन तत्संश्रितानां ततिरपि च नखानां तारकत्वं दधाति अनिशं प्रकाशमधिगन्तुमिच्छया तव भाति सिन्धुतनये पदाम्बुजम् अधिगम्य नूनमभवन् यतो नखानि अत एव कं च तदभुन्नभस्थलम् मराळिकेड्याप्यमराळिकेढ्या सुरद्रुमश्रीरपि विद्रुमश्रीः करांशुकान्ता नखरांशुकान्तापि अम्बद्वयीयं तव चित्रमङ्घ्र्योः चरणाविमौहि करुणानिधेयतः तरुणारुणग्रकिरणानुकारिणौ अनुविन्दतस्तदरविन्दबन्धुताम् अपि साधु चक्र बहुमान्यतां रमे पदमाश्रितस्तव पयोधि कन्यके विपदं न जातु भजतीति साम्प्रतम् अपि तत्परागमधिमौळिधारयन् अपरागतं व्रजति जन्तुरद्भुतम् श्रितः परागं जरटः शशङ्को दृष्टेन तत्र्यम्बकशीर्षगश्रीः स्पृशन्नपि त्वत्पदयोः परागं न जातु तारुण्यमहो जहाति सुरादिमान्यं विधुतोपसर्गं शुभावहं ते मृदुचारुवर्णम् पदं रमेयः प्रणमेज्जपेद्वा दूरादपास्यत्य रमापदं सः पादं त्रपादं तव पङ्कजानां वन्दे भवं देवि तरीतु कामः मस्ते समस्तेऽधपि मञ्जुलाक्षा रागं परागं वहते यदीयम् पदद्वयं यस्तव देवि सेवते प्रभुश्रितानां द्विपदो भवत्यसौ विदुस्वसस्तद्विमुखस्तु यो नरः चतुष्पदं हन्त वदन्ति तं बुधाः पदयोस्तवाम्बरागं प्राहुः स्वाभाविकं वयं त्वेनं पुष्कलरागप्रियतमा हृदयवसत्युपनतं विजानीमः परमकरावलिरम्या बहुरागधराधरोरुविभ्रमभाक् असिहं सहारिगतिका पद्मे पितृवत् पितृप्रसूवच्छ परमकरावलिरम्या बहुरागधराधरोरुविभ्रमभाक् असिहं सहारिगतिका पद्मे पितृवत् पितृप्रसूवच्छ कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः। इति श्रीमद्वेङ्कटाध्वरि विरचिते श्रीलक्ष्मीशास्त्रे सौन्दर्यस्तबकः